ओमो वाचा परं ब्रह्म परं ज्योति प्रणवानन्द रूपिणी अहमेवास्मि सकलं मदन्यो नास्ति कञ्चन निराकारापि साकारा सर्वतत्त्व स्वरूपिणी अकृतज्ञ गुण नित्यं कार्यकारणरूपिणी कदाचिद् हिताकारा कदाचिद् पुरुषाकृति कदाचिदुभयाकारा सर्वकाराहमीश्वरी विरञ्चिं सृष्टिकर्ताहं जगन्माताहमच्युतं रुद्रं संहारकर्ताहं सर्वविश्वविमोहिनी कालिका कमलावाणी मुखं सर्वाहि शक्तय मन्दसादेव संजतास्तथेमं सकलं कलां मत्प्रभाजितं सर्वे युष्माभिर्दि नन्दनां तामपि ज्ञय मां यूयं वृथा सर्वे सामानीं यथा दारुर्मयी नर्तयेन्द्रजालिकं तदैव स्वरूपभूतानि नर्तयाम्यहमीश्वरी मद्याता वादी पवनं सर्वदाहादि हव्यभूकलोकपालं प्रकुर्वन्ति सस्यकर्मण्यनारदं कदाचिद्देव वर्गानं कदाचिदिति जन्मनां करोमि विजयं सम्यक् स्वतन्त्रा निजलीलया अविनाशी परं धाम मायतीतं परत्परं श्रुतयो वर्णयन्ते यत्र धूपं तु ममैव हि सगुणं निर्गुणं चेति मद्रूपं द्विविधं मतं माया सबलितं चेकद्वितीयं तदनाश्रितम्। एं विज्ञया मां देव स्वं स्वं गर्वविहायत भजत प्रणयोपेता प्रकृतिं मा सनातनीम्।